गुरुध्यानम गुरुरादिरनादिश्च गुरुरादिरनादिश्च गुरुः परमदैवतम् गुरुः परमदैवतम् गुरोः परतरं नास्ति गुरोः परतरं नास्ति तस्मै श्रीगुरवे नमः तस्मै श्रीगुरवे नमः श्रीनिवासध्यानम् श्रीनिवासध्यानम् वैकुण्ठवासम् वैकुण्ठवासम् वैकुण्ठत्यागम् वैकुण्ठत्यागम् वैकुण्ठसोदरम् वैकुण्ठसोदरम् वैकुण्ठदम् वैकुण्ठदम् विकुण्ठाजम् विकुण्ठाजम् श्रीनिवासम् श्रीनिवासम् भजे निशम् भजे निशम् लक्ष्मीध्यानम् लक्ष्मीध्यानम् जय पद्मविशालाक्षि जय पद्मविशालाक्षि जय त्वं श्रीपतिप्रिये जय त्वं श्रीपतिप्रिये जय मातर्महालक्ष्मी जय मातर्महालक्ष्मी संसारार्णवतारिणी संसारार्णवतारिणी अथ संकल्पः अथ संकल्पः श्रीमदादिवराहक्षेत्रे श्रीमदादिवराहक्षेत्रे विराजमानस्य विराजमानस्य देवदेवात्मकस्य देवदेवात्मकस्य जगद्रक्षणार्थम् जगद्रक्षणार्थम् अवतीर्णस्य अवतीर्णस्य श्रीमदखिलाण्डकोटि श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य ब्रह्माण्डनायकस्य श्रीवेङ्कटेश्वरस्वामिनः श्रीवेङ्कटेश्वरस्वामिनः अनुग्रहप्रसादेन अनुग्रहप्रसादेन सर्वेषाम् सर्वेषाम् भक्तजनानाम् भक्तजनानाम् आधिव्याधी आधिव्याधी निवृत्तिद्वारा निवृत्तिद्वारा आयुरारोग्य आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थम् ऐश्वर्याभिवृद्ध्यर्थम् विशोचिका विशोचिका कृमिजनिता कृमिजनिता समस्त समस्त दुष्प्रभाव दुष्प्रभाव निवारणार्थम् निवारणार्थम् सर्वारिष्ट सर्वारिष्ट निवृत्तिद्वारा निवृत्तिद्वारा सकलश्रेयः सकलश्रेयः अभिवृद्ध्यर्थम् अभिवृद्ध्यर्थम् राजद्वारे राजद्वारे राजमुखे राजमुखे सर्वदा सर्वदा दिग्विजयसिद्ध्यर्थम् दिग्विजयसिद्ध्यर्थम् अस्मिन् देशे अस्मिन् देशे शीघ्रमेव शीघ्रमेव वापीकूप वापीकूप तटाकादी तटाकादी परिपूरक परिपूरक सुवृष्टिप्राप्तिद्वारा सुवृष्टिप्राप्तिद्वारा सर्वसस्य सर्वसस्य अभिवृद्ध्यर्थम् अभिवृद्ध्यर्थम् बोधन बोधन अभिवृद्ध्यर्थम् अभिवृद्ध्यर्थम् समस्त समस्त पापक्षयार्थञ्च पापक्षयार्थञ्च श्रीमन्महाभारत श्रीमन्महाभारत अन्तर्गते अन्तर्गते विराटपर्वणि विराटपर्वणि यथाशक्ति यथाशक्ति एकोनचत्वारिंश एकोनचत्वारिंश अध्यायान्तर्गत अध्यायान्तर्गत श्लोकपारायणम् श्लोकपारायणम् श्रीभगवत्स्तोत्र श्रीभगवत्स्तोत्र पारायणञ्च पारायणञ्च आचार्यमुखेन आचार्यमुखेन करिष्यामहे करिष्यामहे श्रीकृष्णध्यानम् श्रीकृष्णध्यानम् मन्दारगन्धसंयुक्त मन्दारगन्धसंयुक्तम् चारुहासं चतुर्भुजम् चारुहासं चतुर्भुजम् बर्हिपिञ्छावचूडाङ्गम् बर्हिपिञ्छावचूडाङ्गम् कृष्णं वन्दे जगद्गुरुम् कृष्णं वन्दे जगद्गुरुम् ध्यानम् देवी ध्यानम् या देवी सर्वभूतेषु या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः नमस्तस्यै नमो नमः व्यासध्यानम् व्यासध्यानम् ब्रह्मसूत्रकृते तस्मै ब्रह्मसूत्र
सूत्रकृते तस्मै वेदव्यासाय वेधसे वेदव्यासाय वेधसे ज्ञानशक्त्यवताराय ज्ञानशक्त्यवताराय नमो भगवतो हरेः नमो भगवतो हरेः वैशंपायन उवाच वैशंपायन उवाच इत्येवम् इत्येवम् वादिनं द्रोणं वादिनं द्रोणं कर्णः कर्णः क्रुद्धः क्रुद्धः अभ्यभाषत अभ्यभाषत कर्ण उवाच कर्ण उवाच सदा भवान् सदा भवान् फाल्गुनस्य फाल्गुनस्य गुणैरस्मान् गुणैर विकथसे विकथसे नचार्जुनः नचार्जुनः कलापूर्णः कलापूर्णः मम मम दुर्योधनस्य च दुर्योधनस्य च दुर्योधन उवाच दुर्योधन उवाच यद्येष पार्थः यद्येष पार्थः राधेय राधेय कृतं कार्यं कृतं कार्यं भवेन् मम भवेन् मम ज्ञाताः ज्ञाताः पुनश्चरिष्यन्ति पुनश्चरिष्यन्ति द्वादशाब्दान् द्वादशाब्दान् विशाम्पते विशाम्पते अथैष कश्चित् अथैष कश्चित् एवान्यः एवान्यः क्लीबवेषेण क्लीबवेषेण मानवः मानवः शरैरेनं शरैरेनं सुनिशितैः सुनिशितैः पातयिष्यामि पातयिष्यामि भूतले भूतले वैशंपायन उवाच वैशंपायन उवाच तस्मिन् ब्रुवति तस्मिन् ब्रुवति तद्वाक्यं तद्वाक्यं धार्तराष्ट्रे धार्तराष्ट्रे परन्तप परन्तप भीष्मो द्रोणः भीष्मो द्रोणः कृपो द्रौणिः कृपो द्रोणिः पौरुषं पौरुषं तदपूजयन् तदपूजयन् इति इति श्रीमन्महाभारते श्रीमन्महाभारते विराटपर्वणि विराटपर्वणि एकोन एकोन चत्वारिंशोऽध्यायः चत्वारिंशोऽध्यायः अथ श्री भगवत् स्तोत्रम् अथ श्री भगवत् स्तोत्रम् अव्यक्ताद्व्यक्तमुत्पन्नम् अव्यक्ताद्व्यक्तमुत्पन्नम् व्यक्ताद्यस्तु परोक्षरः व्यक्ताद्यस्तु परोक्षरः यस्मात् परतरं नास्ति यस्मात् परतरं नास्ति तमस्मि शरणं गतः तमस्मि शरणं गतः न प्रधान न च महान् न प्रधानो न च महान् पुरुषश्चेतनो ह्यजः पुरुषश्चेतनो ह्यजः अनयोर्यः परतरः अनयोर्यः परतरः तमस्मि शरणं गतः तमस्मि शरणं गतः चिन्तयन्तो हि यं नित्यं चिन्तयन्तो हि यं नित्यं ब्रह्मेशानादयः प्रभुम् ब्रह्मेशानादयः प्रभुम् निश्चयं नाधिगच्छन्ति निश्चयं नाधिगच्छन्ति तमस्मि शरणं गतः तमस्मि शरणं गतः जितेन्द्रिया महात्मानो जितेन्द्रिया महात्मानो ज्ञानध्यानपरायणाः ज्ञानध्यानपरायणाः यं प्राप्य न निवर्त तन्ते यं प्राप्य न निवर्तन्ते तमस्मि शरणं गतः तमस्मि शरणं गतः एकांशेन जगत् सर्वम् एकांशेन जगत् सर्वम् अवस्तभ्य विभुस्थितः अवस्तभ्य विभुस्थितः अग्राह्यो निर्गुणो नित्यः अग्राह्यो निर्गुणो नित्यः तमस्मि शरणं गतः तमस्मि शरणं गतः सोमार्काग्निमयं तेजः सोमार्काग्निमयं तेजः या च तारमयी द्युतिः या च तारमयी द्युतिः दिवि संज्ञा
संजायते योयम् दिवि संजायते योयम् समहात्मा प्रसीदतु समहात्मा प्रसीदतु गुणादिर्निर्गुणश्चाद्यः गुणादिर्निर्गुणश्चाद्यः लक्ष्मीवांश्चेतनो ह्यजः लक्ष्मीवांश्चेतनो ह्यजः सूक्ष्मः सर्वगतो योगी सूक्ष्मः सर्वगतो योगी समहात्मा प्रसीदतु समहात्मा प्रसीदतु सांख्ययोगाश्च ये चान्ये सांख्ययोगाश्च ये चान्ये सिद्धाश्च परमर्षयः सिद्धाश्च परमर्षयः यं विदित्वा विमुच्यन्ते यं विदित्वा विमुच्यन्ते समहात्मा प्रसीदतु समहात्मा प्रसीदतु अव्यक्तः समधिष्ठाता अव्यक्तः समधिष्ठाता ह्यचिन्त्यः सदा सत्परः ह्यचिन्त्यः सदा सत्परः अस्थितिः प्रकृतिश्रेष्ठः अस्थितिः प्रकृतिश्रेष्ठः समहात्मा प्रसीदतु समहात्मा प्रसीदतु क्षेत्रज्ञः पञ्चधा भुङ्क्ते क्षेत्रज्ञः पञ्चधा भुङ्क्ते प्रकृतिं पञ्चभिर्मुखैः प्रकृतिं पञ्चभिर्मुखैः महान् गुणांश्च यो भुङ्क्ते महान् गुणांश्च यो भुङ्क्ते समहात्मा प्रसीदतु समहात्मा प्रसीदतु सूर्यमध्ये स्थितः सोमः सूर्यमध्ये स्थितः सोमः तस्य मध्ये च या स्थिता तस्य मध्ये च या स्थिता भूतबाह्या च या दीप्तिः भूतबाह्या च या दीप्तिः समहात्मा प्रसीदतु समहात्मा प्रसीदतु नमस्ते सर्वतः सर्वम् नमस्ते सर्वतः सर्वम् सर्वतोक्षिशिरोमुख सर्वतोक्षिशिरोमुख निर्विकार नमस्तेस्तु निर्विकार नमस्तेस्तु साक्षी क्षेत्रे व्यवस्थितः साक्षी क्षेत्रे व्यवस्थितः अतीन्द्रिय नमस्तुभ्यम् अतीन्द्रिय नमस्तुभ्यम् लिङ्गैर्व्यक्तैर्नमीयसे लिङ्गैर्व्यक्तैर्नमीयसे ये च त्वां नाभिजानन्ति ये च त्वां नाभिजानन्ति संसारे संसरन्ति ते संसारे संसरन्ति ते कामक्रोधविनिर्मुक्ताः कामक्रोधविनिर्मुक्ताः रागद्वेषविवर्जिताः रागद्वेषविवर्जिताः नान्यभक्ता विजानन्ति नान्यभक्ता विजानन्ति न पुनर्नारकाद्विजाः न पुनर्नारकाद्विजाः एकान्तिनो हि निर्द्वन्द्वा एकान्तिनो हि निर्द्वन्द्वा निराशीः कर्मकारिणः निराशीः कर्मकारिणः ज्ञानाग्नि दग्धकर्माणः ज्ञानाग्निदग्धकर्माणः त्वां विशन्ति विनिश्चिताः त्वां विशन्ति विनिश्चिताः अशरीरं शरीरस्थम् अशरीरं शरीरस्थम् समं सर्वेषु देहिषु समं सर्वेषु देहिषु पुण्यपापविनिर्मुक्ताः पुण्यपापविनिर्मुक्ताः भक्तास्त्वां प्राविशन्त्युता भक्तास्त्वां प्राविशन्त्युता इति श्रीमन्महाभारते श्रीमन्महाभारते शान्तिपर्वणि शान्तिपर्वणि भगवत्स्तोत्रे भगवत्स्तोत्रे षोडशश्लोकाः षोडशश्लोकाः अथ नवग्रह प्रार्थना अथ नवग्रह प्रार्थना आदित्याय च सोमाय मङ्गलाय बुधाय च आदित्याय च सोमाय मङ्गलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः अथ क्षमा प्रार्थना क्षमा प्रार्थना यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् यदक्षरपदभ्रष्टं मात्राहीनं च यद्
भवेत् तत्सर्वं क्षम्यतां देवनारायण नमोऽस्तुते तत्सर्वं क्षम्यतां देवनारायण नमोऽस्तुते अथलोकक्षेमप्रार्थना अथलोकक्षेमप्रार्थना स्वस्ति प्रजाभ्यः परिपालयन्तान्याज्येन मार्गेण महीं महिषाः स्वस्ति प्रजाभ्यः परिपालयन्तान्याज्येन मार्गेण महीं महिषाः ॐ ब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु ॐ ब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु अथ भगवत्समर्पणम् अथ भगवत्समर्पणम् कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रवृते स्वभावात् कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रवृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि अथ मङ्गलम् अथ मङ्गलम् श्रियः कान्ताय कल्याण निधये निधयेऽर्थिना श्रियः कान्ताय कल्याण निधये निधयेऽर्थिना श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्